पदं ते कीर्तिनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठी कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदायन्यस्तं ये दृष दयमानेन मनसा नखैर्नकस्त्रीणाम् करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते फलानि स्वस्तेभ्यः किशलयकराग्रेण दधता दरिद्रेभ्यो भद्रा श्रियमनिशमः दधतौ ददाने दीनेभ्यः श्रियमनिसमसानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवस्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषरणम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः तस्ते खेलं भवनकलहं सा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितलादाचक्षाणम् चरणकमलं चारुचरिते चरिते गतास्ते मञ्चत्वम् द्रुहिण हरिरुद्रे स्वरभृतः सिंह कपटघटितप्रच्छदपटः त्वदीयानां भासाम् प्रतिफलनरागारुणतया शरीरशृङ्गारो प्रसैव दृशां दोग्धिकुतुकम्